वर्तो अस्तु प्रगस्वानगस्त आदित्य शिक्षति व्रतेन न हन्यते न जीयते त्वोतो नैनमगुंहो अश्नोत्यन्तितो न दूरात् ॐ आसत्येन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्यजेन सविता रथेन देवो जाति भुवना विपश्यन् उद्वयन्तमसस्परिपश्यन्तो ज्योतिरुत्तरम् देवं देवत्रा सूर्यमगन्मज्योतिरुत्तमम् उदुत्किञ्जातवेदसं देवं वहन्ति केतवः दृशे विश्वागसूर्यम् चित्रं देवानामुदगातनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्थुषश्च तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतको शृणवाम शरदः शतं शरदः शतमजीतास्याम शरदः शतं ज्योक्च सूर्यं दृशे य उदगान् महतोर्नवाद्विभ्राजमानः शरीरस्य मध्य वृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु आसत्येन रकसा